श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ चतुर्दशोऽध्यायः। श्रीभगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यद्गात्वा मुनयश्चर्वे परां सिद्धिमितो गताः। इदञ्ज्ञानमुपाश्रित्य मम साधर्ममागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च। मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति या तासां ब्रह्म महद्योनिरहं बीजप्रदः। सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन सानघ। रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम्। प्रमादालस्तमश्चज्ञानजं विद्धि मोहनं सर्वदेहिनां। प्रमादालश्च निद्राभिस्तन्निबध्नाति भारत। सत्त्वं सुखे सञ्जयति रजः कर्मणि भारत। ज्ञानमवृत्तु तमः प्रमादे सञ्जयत्तु च। रजस्तमश्चाभिभूय सत्यं भवति भारत। रजःसत्त्वं तमश्चैव तमःसत्त्वं रजस्तथा। सर्वद्वारेषु देहेऽस्मिन् प्रकाशयुपजायते ज्ञानं यदा तथा विद्यात् विविधं सत्त्वमित्युतः। लोभः प्रवृत्तिरारम्भः कर्मनाशमस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ। अप्रकाशप्रवृत्तिश्च प्रमादो मोह एव च। तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन। यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदुत्तमविदां लोकान् अमलान् प्रतिपद्यते। रजसि प्रलयं गत्वा कर्मसङ्गेषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते। कर्मणः सुकृतिस्याहुः सात्विकं निर्मलं फलम् रजस्तस्य फलं दुःखम् अज्ञानं तमसः फलम्। सत्त्वात् सञ्जयते ज्ञानं रजसो लोभ एव च। प्रमादमोहौ तमसो भवतो ज्ञानमेव च। ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसा। जघन्यगुणवृत्तिश्च अधो गच्छन्ति तामसाः। गान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। गुणानेतान्नतत्त्रीन् देहि देहसमुद्भवन् जन्ममृत्युचरा दुःखैर्विमुक्तो मृतमश्नुते। कैर्लिङ्गस्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचार कथं चैतान् तिन् गुणान् नतिवर्तते।
प्रकाशै च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणर्यो न विचाल्यते गुणावर्तन्त युक्त्येव योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोष्टाश्मकञ्चनाः तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः तुल्यो मित्रादिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स युज्यते माञ्च यो व्यभिचारेण भक्तियोगेन सेवते स गुणान् समतीत्यैतान् ब्रह्मभूयायुषा कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्यस्य च शाश्वतस्य धर्मस्य सुखसैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्थोऽध्यायः। श्रीकृष्णार्पणमस्तु।